श्रुतिस्मृतिपुराणानाम् आलयं करुणालयं नमामि भगवत्पादशङ्करं लोकशङ्करम्। अपार करुणासिन्धुं ज्ञानदं शान्तरूपिणं श्रीचन्द्रशेखरगुरुं प्रणमामि मुदान्वहम्। सौन्दर्यलहरी। शिवशक्त्या युक्तः यदि भवति शक्तः प्रभवितुं न चेदेवं देवः न खलु कुशलस्पन्दितुमपि अतस्त्वामाराध्यां हरिहरविरिञ्चादिभिरपि प्रणन्तुं स्तोतुं वा कथमकृतपुण्यः प्रभवति। तनीयांसुं पांसुं तव चरणपङ्केरुहभवं विरिञ्चिः सञ्चिन्वन्ने विरचेति लोकानविकलं महत्येनं शौरिः कथमपि सहस्रेण शिरसां हरः संक्षुद्येनं भजति वसुधोद्धूलनविधिम्। अविद्यानाम् अन्तस्तिमिरमिहिरद्वीपनगरी जटानां चैतन्यस्तबकमकरन्धश्रुतिझरी दरिद्राणां चिन्तामणिगुणनिका जन्मजलधौ निमग्नानां दंष्ट्रा मुररिपुवराहस्य भवति। त्वदन्यः पाणिभ्याम् अभयवरतो देवतगणः त्वमेका नैवासि प्रकटितवराभीत्यविनया भयात्रातुं दातुं फलमपि च वाञ्छा समधिकं शरण्ये लोकानां तव हि चरणावेव निपुणौ। हरिस्त्वामाराध्य प्रणतजनसौभाग्यजननीं पुरा नारी भूत्वा पुररिपुक्षोभमनेति स्मरोऽपि त्वां नत्वा रतिनेन लेख्येन वपुषा मुनीनामप्यन्तः प्रभवति हि मोहाय महतां। धनुष्पुष्पं मौर्वी मधुकरमयी पञ्चविशिखाः वसन्तः सामन्तः मलयमरुदायोदनरसः तदाप्येकः सर्वं हिमगिरिसुते कामपि कृपाम् अपाङ्गात्ते लब्ध्वा जगदिदमनङ्गो विजेते। गुणत्काञ्चीदामा करिकलभकुम्भस्तनरता परीक्षीणा मध्ये परिणतशरच्चन्द्रवदना धनुर्बाणान् पाशं श्रिणिमपि दधाना करतलैः पुरस्तादास्तां नः पुरमथितुराहो पुरुषिका। सुधाः सिन्धोर्मध्ये सुरविटपिवाटी परिवृते मणिद्वीपे नीपोपवनवति चिन्तामणिगृहे शिवाकारे मञ्चे परमशिवपर्यङ्कनिलयां भजन्ति त्वां धन्याः कतिचन चिदानन्दलहरीं। महीं मूलाधारे काव्यमणिमूले हुतवहं स्थितं स्वाधिष्ठाने हृदिमृतमाकाशमुपरि मनोऽपि भ्रूमध्ये सकलमपि भूत्वा कुलपथं सहस्रारे पद्मे सहरहसि पद्या विहरसे। सुधाधारासारैः चरणयुगलान्तर्विकलितैः प्रपञ्चं सिञ्चन्ति पुनरपि रसाम्नाय महसः अवाप्य स्वां भूमिं निजगपमद्दुष्टवलयं स्वमात्मानं कृत्वा स्वभिषिकुलकुण्ठे कुहरिणी। चतुर्भिः श्रीकण्ठैः शिवयुवतिभिः पञ्चभिरपि प्रभिन्नाभिः शम्भोः नवभिरपि मूलप्रकृतिभिः चतुश्चत्वारिंशद्वस्तुकलाश्रत्रवलेत् त्रिरेखाभिस्तार्धं तव शरणकोणाः परिणताः। त्वदीयं सौन्दर्यं तुहिनगुरितन्ये तुलयितुं कवीन्द्राः कल्पन्ते कथमपि विरिञ्चि प्रभृतयः। यदा लोकोत्सुक्यात् अमरललना याति मनसा तपोभिर्दुष्प्रापामपि गिरिशसायुज्यमदवीं। नरं वर्षीयांसं नैन विरसं नर्मसुजटं तवापाङ्गे लोके फलितमुद्धावन्ति शतशः। गणद्वेनीबन्धाः कुटकंसविस्तृतवितया हठात् त्रुट्यत्काञ्चः विकलितदुकूला युवतयः। क्षितौ 56 विषमधिकपञ्चाशदुदुगे हुताशे 62 चतुरधिकपञ्चाशदनिले दिवि 32 मनस्य 64 मयूखाः तेषामपि उपरि तव पादाम्बुजयुगं। शरज्ज्योत्स्ना शुद्धां शशियुतजटाजूटमकुटां परत्रा सत्राणस्फटिकघटिका पुस्तकधरां सकृन्नत्वा नत्वा असमिव सतां सन्निधत्ते मृदुक्षीरद्राक्षा मधुमधुरीणाः फणितयः। कवीन्द्राणां चेतः कमलवनबालातपरुचिं भजन्ते ये सन्तः कचित् अरुणामेव भवति। विरिञ्चिः प्रेयस्याः तरुणतरशृङ्गालरहरी गभीराभिः वाग्भिः विदधति सतां रञ्जनमयी। सवित्रीभिः वाचां शशिमणिशिलाभङ्गरुचिभिः वशिन्द्यात् गाभिस्त्वां सहजननि सञ्चिन्तयत्यः। सकर्ता काव्यानां भवति महतां भङ्गिरुचिभिः वचोभिः वाग्देवी वदनकमलामोदमुदरैः तनुच्छायाभिस्ते तरुणतरुणिश्रीसरणिभिः दिवं सर्वाम् उर्वीम् अरुणिमग्नां स्मरति यः भवन्तस्य तस्य द्वनहरणशालीननयनाः सहोर्वश्यावश्याः कतिकथनगीर्वाणगणिकाः मुखं बित्वं कृत्वा कुशमिकमदस्तस्य ददः हरार्घ्यं जायेथा हरमैषुते मन्मथकलां ससज्जः संक्षोभं नेति वर्ता इत्यलघु त्रिलोकीमप्याशु भ्रमेतिरवीन्दुस्तनयुगां किरन्तीमङ्गेभ्यः किरणकुरुम्बामतरसं हृदि त्वामादत्ते हिमकिरशिलामूर्तिमिव यः समर्पाणां दर्पं शमेति शकुन्ताधिपैव ज्वरपृष्टान् दृष्ट्या सुखयति सुधाधारसया तटिल्लेखा तन्वीं तपनशशवैश्वानरमयीं निषण्णां षण्णामप्युपरि कमलानां तव कलां महापद्माटव्यां मृदमलमाये स्मंसा महान्तः पश्यन्तः ददरि परमाह्लादरहरीं भवानि त्वं दासे मयि वितरदृष्टिं सगुरुणाम् इति स्तोत्रं वाञ्छन्ने कथयति भवानि त्वमिति यः तदेव त्वं तस्मै दिशसि निजसायुज्यपदवीं मुकुन्द ब्रह्मेन्द्रस्फुटमुकुटनीराजितपदां त्वया हृत्वा वामं वपुः अपरितृप्तेन मनसा शरीरार्धं शम्भोः अपरमपि शङ्के हृतमभूत् यदेतत्तद्रूपं सकुलमुरुनाभं त्रिनयनं कुचाभ्यामानम्रं कुटिलशशिचूडालमकुडं जगत्सूते धाता हरिरवति रुद्रक्षपेते तिरस्कुर्वन्नेतस्वमपि वपुरीशस्तिरेति सदा पूर्वः सर्वं सयुतमनुगृह्णाति शिवः तवाज्ञामालम्ब्य क्षणतच्छलितयोः भ्रूलतिकयोः त्रयाणां देवानां त्रिगुणजनितानां तव शिवे भवेत् पूजा पूजा तव चरणयोः या विरचिता तदा हि त्वत्पादोद्वहनमणिपीठस्य निकटे स्थिता ह्येते शश्वति मुकुलितकरोत्तं समुकुटाः विरिञ्चिः पञ्चत्वं व्रजति हरिराप्नोति विरतिं विनाशं कीनाशो भजति धनदो याति निधनं वितन्त्री माहेन्द्री विततिर्विसम्मीलितदृशा महासंसारेऽस्मिन् विहरति सति त्वत्पतिरसौ जपो जल्पः शिल्पं सकलमपि मुद्रा विरचना यतिः प्रादक्षिण्यक्रमणम् अशनाद्याहुतिविधिः प्रणामः संवेशः सुखमखिलमात्मार्पणदृशा सपर्यापर्यायस्तव भवति यन्मे विलसितं सुधामप्यास्वाद्य प्रतिभे जरामृत्युहरिणीं विपद्यन्ते विश्वे विदिशतमखाद्यादिवशदः करालं यक्ष्वेलं कबलितवतः कालकरणा न शम्भोस्त्वन्मूलं तव जननि ताटङ्गमिहिमा किरीटं वैरिञ्चं परिहर पुनः कैटवभिदः कठोरे कोठीरे स्खलसि जहि जम्बारिमुकुटं प्रणम्रेष्वेतेषु प्रसवमुपयातस्य भवनं भवस्या अभ्युत्थाने तव परिजनोक्तिर्विजेते सदोहोद्भूताभिः घृणिभिः अणिमाद्याभिः अभितः निषेव्ये नित्ये त्वामहमिति सदा भावेति यः किमाश्चर्यं तस्य तृणेन समृद्धिं तृणवतः महासंवर्ताग्निर्विरचेति गिराजनविधिम् चतुष्षष्ट्या तन्त्रैः सकलमतिसन्धाय भुवनं स्थितस्तत्सिद्धप्रसवपरतन्त्रैः पशुपतिः पुनस्त्वन्निर्बन्धात् अखिलपुरुषार्थैकघटना स्वतन्त्रं ते तन्त्रं क्षितितलमवातीतरतिदं शिवशक्तिः कामः शिथिरति रविशीतकर्णः स्मरोऽहंसः शक्नुस्तद् च परामाहरयः हरिर्देहाभिः त्रिसृभिरवसानेषु घटिता भजन्ते वर्णास्ते तव जननि मामामवेताम् स्मरं योनिं लक्ष्मीं त्रिदेमिदमादौ तव मनोः निधायेके नित्ये निरवधि महाभोगरसिकाः भजन्ति त्वां चिन्तामणिकणिकबद्धाक्षणलयाः शिवाग्नो जुह्वन्तः सुरभिघृतधारा आहुतिशतैः शरीरत्वं नः शम्भोः शशिमिहिरवक्षोरुहयुगं तवात्मानं मन्ये भगवति नवात्मानमनघम् अतः शेषशेषीत्ययम् उभयसाधारणतया स्थितः सम्बन्धो वां समरसपरानन्दपरयोः मनस्त्वं व्योमत्वं मरुदसि मरुत्सारथिरसि त्वमापस्त्वं भूमिस्त्वयि परिणतायां नहि परं त्वमेव स्वात्मानं परिणमयितुं विश्वभुषा चिदानन्दाकारं शिव इति भावेन विभृशे तवाज्ञाचक्रस्थं तपनशशिकोटिद्युधरं परं शम्भुं वन्दे परिमिलितपार्श्वं परचिता यमाराध्यन्ने भक्त्या शुचीनां विषये निरालोके लोके निवसति भालोकवसने विशुद्धौ ते शुद्धस्फटिकविशदं व्योमजनकं। शिवं सेवे देवीमपि शिवसमानव्यवसिता वयोः कान्त्या यान्त्याः शशिकिरणसारूप्यसरणे विधूतान्तर्ध्वान्ता विलसति चकोरीव जगति समुन्मीलत्संवित्कमलमदकरन्दैकरसगं भजेऽहं सद्वन्तं किमपि महतां मानसचरं यदालापादृष्टादश पुण्डितविद्यापरिणतिः यदा दत्ते दोषात् गुणमखलमभ्यः पैव तव स्वाधिष्ठाने हुतमहमधिष्ठाय निरतं तमीडे संवर्तं जननि महतीं तां च समयां यदा लोके लोकान् दहति महति क्रोधगलिते तयार्द्राया दृष्टिः शिशिरमुपचारं रचेति तटित्वं त्वं शक्त्या तिमिरपरिभन्ति स्फुरणया स्मरन्नानारत्नाभरणपरिणद्धेन्द्रधनुषं तव श्यामं मेघं कमिपि मणिपूरैकशरणं निषेवे वर्षन्तं हरमिहिरतप्तं त्रिभुवनं तवाधारे मूले सहसमयया लास्यपरया नवात्मानं मन्ये नवरसमहाताण्डवनटम् उभाभ्यामेदाभ्याम् उदेविधिमुद्दिश्य देया सनाथाभ्यां जज्ञे जनकजननीमज्जगदिदं गतेर्माणिक्यत्वं गगनमणिभिः सान्द्रघटितं किरीटं ते हैमं हिमगिरिसुते कीर्तयति यः सनीडेच्छायाच्छृणशबलं चन्द्रशुक्लं धनुःशौनासीदं किमिति न निबध्नाति तृष्णां धुनोतुद्भान्तं न स्तुलितदलितेन्दीवरवनं घनश्लितष्णक्ष्णं चिगुरनिकुरुम्बं तव शिवे यदीयं सौरभ्यं सहजमुपलब्धं सुमनसः असत्यस्मिन् मन्ये बलमथनवाटीविटपिनां तनोतुक्षेमं नः तव वदनसौन्दर्यलहरी परीवाघा स्रोतःसरणिरिव सीमन्तसरणिः वहन्ती सुन्दूरं प्रबलकबरीभारतिमिर दृशां वृन्दैर्बन्दीकृतमिव नवीनार्ककिरणम् अरालैः स्वाभाव्यात् अलिकलभसश्रीभिः अलकैः परीतं ते वक्त्रं परिहसति पङ्केरुहरिचिं दरस्मेरेऽस्मिन् दशनरुचिकिञ्जल्करुचिते सुगन्धो माद्यन्ति स्मरदहनचक्षुर्मधुलिहः ललाटं लावण्यद्युतिविमलमाभाति तव यत् द्वितीयं तन्मन्ये मकुटघटितं चन्द्रशकलं विपर्यासन्यासात् उभयमपि सम्भूय च मिथः सुधालेपश्रुतिः परिणमतिराकाहिमकरः भ्रुवो भुग्ने किञ्चिद्भवनभयभङ्गव्यसनिनि त्वदीये नेत्राभ्यां मधुकररुचिभ्यां धृतगुणं धनुर्मन्ये सर्वेतरगृहीतं रतिपतेः प्रकोष्ठे मुष्टौ च स्थगयति निगूढान्तरमुमे अहस्सूते सव्यं तव नेन मात्कात्मकतया त्रियामां वामं ते सृजति रजनीनायकतया तृतीया ते दृष्टिः दरदलितहेमाम्बुजरुचिः समाधत्ते सन्ध्यां निवसनिशयोः अन्तरचरीं विशाला कल्याणी स्फुचरयोध्या कुवलयैः कृपाधाराधारा किमपि मधुरा भोगवतिका अवन्ती दृष्टिस्ते बहुनगरविस्तारविजया ध्रुवं तत्तन्नाम व्यवहरणयोग्या विजेते कवीनां सन्दर्भस्तवगमकरन्दैकरसगं कडाक्षव्याक्षेपभ्रमरकलभूकर्णयुगलम् अमुञ्चन्तो दृष्ट्वा तव नवरसास्वादतरलावसूया संसर्गात् अलिकनेनं किञ्चिदरुणं शिवे शृङ्गारार्द्रात् इतरजने कुत्सनपरा शरोषा गङ्गायां गिरिशचरिते विस्मेवति हराहिभ्यो भीता सरसिरुहसौभाग्यजननी सखीषु स्मेराते मयि जननि दृष्टिः गते कर्णाभ्यर्णं गरुतैव पक्ष्माणि ददति पुरां भेतुश्चित्तप्रशमरसविद्रावणफले इमे नेत्रे गोत्राधरपतिकुलोत्तंसकलिके तवाकर्णाकृष्टस्मरशरविलासं कलेतः विभक्तत्रैवर्ण्यं व्यतिकरितलीलाञ्जनतया विभाति त्वन्नेत्रत्रितेमिदम् ईशानदैते पुनः सृष्टुं देवान् दुर्हिण हरिरुद्रानुपरतान् रजःसत्त्वं विभ्रत्तमिति गुणानां त्रयमिव पवित्रीकर्तुं नः पशुपतिपराधीनहृदये दयामित्रैः नेत्रैः अरुणधवलश्यामरुचिभिः नतश्रोणो गङ्गा तपनतनये जिध्रूमुं त्रयाणां तीर्थानाम् उपनेसि सम्भेदमनगं निमेषोन्माषभ्यां प्रलयमुदीयं याति जगति तवेत्याहुः सन्तः धरणितरराजन्यतनये त्वदुन्मेषाज्जातं जगदिदमशेषं प्रलयतः परित्रातुं शङ्के परिहृतनिमेषास्तव दृशः तवापर्णे कर्णे जपनेन पैशून्यचिकिता नीयन्ते तोये नियतमनिमेषाश्च इयञ्च श्रीः बद्धच्छदपुटकवाटं कुवलयं जहाति प्रत्युषे निशि च विघटय्य प्रविशति दृशाद्राघीयस्या दरदलितनीलोत्पलरुचा। दवीयांसं दीनं स्नपय कृपया मामपि शिवे। अनेनायं धन्यो भवति न च ते हानिरीयता वने वा हर्म्ये वा समकरनिपातो हिमकरः। अरालं ते पालीयुगलमकराजन्यतनये न केषामाधत्ते कुसुमशरकोदण्डकुतुकं। तिरश्चीनो यत्र श्रवणपथमुल्लङ्घ्य विलसन् अपाङ्गव्यासङ्गः निशति सरसन्धानदिषणां। स्फुरद्गण्डाभोगप्रतिफलितताडङ्गयुगलं चतुश्चक्रं मन्ये तव सुखमिदं मन्मथरथं। यमारुह्यदृश्यत्यवनिरथमर्केन्दुचरणं महावीरः मारः प्रमथपतये सज्जितवते। सरस्वत्याः सूक्तीः अमृतलहरी कौशलहरीः पिबन्त्याः शर्वाणि श्रवणचुलुकाभ्याम् अविरलं। चमत्कारश्लाघाचलितशिरसः कुण्डलगणः झणत्कारैस्तारैः प्रतिवचनमाचष्टैव ते। असौ नाशावंशस्तु हिनगिरवंशध्वजपटी त्वदीयो नेदीयः फलतु फलमस्माकमुचितं। वहत्यन्तर्मुक्ताः शिशिरकरविश्वासगलितं समृद्ध्या यत्तासां बहिरपि च मुक्तामणिधरः। प्रकृत्या रक्तायास्तव सुदति सन्दक्षितरुचेः प्रवक्ष्ये सादृश्यं जनेतु फलं विद्रुमलता। नबिम्बं तद्बिम्बप्रतिफलनरागादुर्णितं तुलामध्यारोढुं कथमिव विलज्जेत कलया। स्मितज्योत्स्नाजालं तव वदनचन्द्रस्य पिबदां चकोराणामासीत् अतिरसतया चञ्चुचढिमा। हसस्ते शीतांशोः अमृतलहरीमाम्लरुचयः पिबन्ति स्वच्छन्तं निशि निशि भृशं काञ्चिकधिया। अविश्रान्तं पत्युर्गुणगणकथाम्रेण जपा जपा पुष्पच्छाया तव जननि जिह्वा जयति सा। यदग्रासीनायाः स्फटिकदृशदच्छमयी सरस्वत्या मूर्तिः परिणमति माणिक्यवपुषा। रणे जित्वा दैत्यान् अपहृतशिरस्त्रैः निवृत्तैः चण्डांशस्त्रिपुरहरनिर्माल्यविमुखैः विशाखेन्द्रोपेन्द्रैः शशिविशदकर्पूरशकला विलीयन्ते मातस्तव वदनताम्बूलकबलाः। विपञ्चा गायन्ती विविधमपदानं पशुपतेः त्वयारब्धे वक्तुं चलितशिरसा साधुवचने। तदीयैः माधुर्यैः अपलपिततन्त्रीकलरवां निजां वीणां वाणी निचलेति चोलेन निभृतं। कराग्रेण स्पष्टं तु हिनगिरिणा वत्सलतया गिरीशे नोदस्तं महुरधरपानाकलतया। करग्राह्यं शम्भोः मुखमुखरवृन्दं गिरिसुते कथं कारं ब्रूमः तव चुबकमौपम्यरहितम्। कराग्रेण स्पष्टं तु हिनगिरिणा वत्सलतया गिरीशे नोदस्तं महुरधरपानाकलतया। करग्राह्यं शम्भोः मुखमुखरवृन्दं गिरिसुते कथं कारं ब्रूमः तव चुबकमौपम्यरहितं। भुजाश्लेषान्नित्यं पुरदमयितुः कण्टकवती तव ग्रीवा धत्ते मुखकमलनालश्रियमियं। स्वतश्चेता गाला गुरुबहुलजम्भालमलिना मृणालीलालित्यं वहति यदधोहारलतिका। गले रेखास्तिस्रः गतिगमकगीतैकनिपुणे विवाहव्यानद्धप्रगुणगुणसङ्ख्याप्रतिभुवः। विराजन्ते नानाविधमधुरराकाकरभुवां त्रयाणां ग्रामाणां स्थितिनियमसीमानैव ते। मृणालीमृद्वीनां तव भुजलतानां चतसृणां चतुर्भिः सौन्दर्यं सरसिजभुवस्तौति वदनैः। नखेभ्यः सन्त्रस्यन्ने प्रमथमथनान्धान्तिकरिपोः चतुर्णां शीर्षाणां सममभिमस्तार्पणधिया। नखानाम् उद्योतैः नवनलिरागं विहसतां कराणां ते कान्तिं कथे कथयामः कथमुमे। कयाचिद्वा साम्यं भजतु कलया हन्तकमलं यदि क्रीडल्लक्ष्मी चरणतललाक्षारसजनं। सन्देवि स्कन्दद्विपनपदवीतं स्तनयुगं तवेदं न खेदं हरसतं प्रस्मृतमुखं। यदालौक्याशङ्का आकुलितहृदयः हासजनकः सुकम्बो हेरम्बः परिमृशति हस्तेन झटिति। अमूते वक्षोजावमृतरसमाणिक्यकुतुपौ न सन्देहस्पन्दः नगपतिपताके मनसिनः। पिबन्तौ तौ यस्मादभिहितवधूसङ्घरसिकौ कुमारा अद्याभिद्वरदवदनक्रौञ्चदलनौ। वहत्यम्बस्तम्बेरमदजुकुम्भप्रकृतिभिः समारब्धां मुक्तामणिभिः अमलां हारलतिकां। कुचाभोगो बिम्बाधरुचिभिरन्तश्च बलितां प्रतापव्या मिश्रां पुरदमेतुः कीर्तिमिवते। तव स्तन्यं मन्ये धरणिधरकन्ये हृदयतः पयः पारावारः परिवहति सारस्वतमिव दयावत्या दत्तं द्रविडशिशिरास्वादितवेत्कवीनां प्रौढानाम् अजनि कमनीयः कवयिता हरक्रोधज्वालाभिः अवलीढेन वपुषा गभीरेते नाभिः सरसि कृतसङ्गो मनसिजः समुत्तस्मादचलतनये धूमलतिका जनस्तां जानीते तव जननिरोमावलिरति यदेतत्कालिन्दीतनतरुङ्गाकृति शिवे कृशे मध्ये किञ्चिज्जननि तव यद्भाति सुधियां विमर्दादन्योन्यं कुचकलशयोः अन्तर्गतं तनूभूतं व्योमपुरुषदिवनाभिं कुहरिणीं स्थिरो गङ्गावर्तः सरमुकुलरोमावलिलता कुलावालं कुण्डं कुसुमशरतेजो हुतभुजः रतेर्लीलागारं किमपि तव नाभिर्गिरिसुते बिलद्वारं सिद्धेः गिरिशनेनानां विजेते निसर्गक्षीणस्य स्तनचरवडेर्क्रमजुषः नमन्मूर्तेः नारीतिलकशनकैस्तृष्टितीव चिरन्ते मध्यस्य त्रुटिततृणीतीरतरुणां समावस्थास्तीं नः भवतु कुशलं शैलतनये। कुजौ सद्यः स्विद्यत्तटघटितकूर्पासभिद्रौ कषन्तौ दोर्मूले कनककलशाभू कलयता तव त्रातुं भङ्गादलमिति वलग्नं तनुभुवा त्रिधानद्धं देवि त्रिवरिरवलीरवल्लिभिरिव गुरुत्वं विस्त्वारं क्षितिधरपतिः पार्वतिनिचान्नितम्बादाच्छिद्यत्वैहरणरूपेण निरते अतस्ते विस्तीर्णः गुरुमयविशेषां वसुमतीं नितम्बप्राग्भारः स्थगयति लघुत्वं नयति च करीन्द्राणां शुण्ठान् कनककदलीकाण्डपटलीवाभ्यामूरुभ्यामुभ्यं भवति सुवृत्ताभ्यां पत्युः प्रणतिकठिनाभ्यां गिरिसुते विधिज्ञे जानुभ्यां विबुधकरिकुम्भद्वयमसि पराजेतुं मृद्वं द्रुगुणशरगर्भो गिरिसुते निशो जङ्घेते विषमशिखो बाणभगत रग्रे दृश्यन्ते दशशरफलाः पादयुगलीनखाग्रच्छद्मानः सुरमकुटशाणैकनिशिताः श्रुतीनां मूर्धानः दधति तव योषेखरतया ममाप्येतु मातः शरसि दया देहि चरणौ ययोः पाद्यं पातः पशुपतिजटाजूटतटिनी ययोर्लाक्षालक्ष्मीः अरुणहरिचूडामणिरुचिः नमो वाकं ब्रूमः नयनरमणीयाय पतयोस्तवास्मि द्वन्द्वाय स्फुटिररुचिरसालक्तवते असूयत्यन्तं यदिभिहरणाय स्पृहेते पशूनामीशानः प्रमदवनकङ्केलितरवे मृषा कृत्वा गोत्रस्करणमतवैलक्षण्यमिदं ललाटे भर्तारं चरणकमले ताडयति ते चिरादन्तशल्यं दहनकृतमुन्मूलितवता तुलाकोटिक्वाणैः किलिकिलितमीशानरिपुणां हिमानी हन्तव्यं हिमगिरिवासैकचतुरौ निशायां निद्राणां निश्चरं भागे च विशदौ वरं लक्ष्मीपात्रं श्रीमतिसिजन्तौ समीनां सरोजं त्वत्प्रोदौ जननि चेतश्चित्रमिह किं वदन्ते कीर्तीनां प्रपदं पदं देवी विपदां कथं नीतं सद्भिः कठिनकमठीकर्परतुलां कथं वा बाहुभ्याम् उपयमनकाले पुरभिदा यदा दायन्यस्तं दृशति दयमानेन मनसा नखेर्नाकस्त्रीणां करकमलसङ्कोचशशिभिः तरूणां दिव्यानां हसतेव ते चण्डिचरणौ फलानि स्वस्थेभ्यः किसले कराग्रेण ददां दरिद्रेभ्यो भद्रां श्रीमनुष्यमन्नः ददौ ददाने दीनेभ्यः श्रियमनुष्यमासां श्रीममन्तं सौन्दर्यप्रकरमकरन्दं विकिरति तवास्मि मन्दारस्तबकुसुभगे यातु चरणे निमज्जन्मज्जीवः करचरणषट्चरणताम् पदन्यासक्रीडापरिचयमिवारुद्धमनसः स्खलन्तस्ते खेलं भवनकलहंसा न जहति अतश्चेषां शिक्षां सुभगमणिमञ्जीरणितच्छलाराजक्षाणं चरणकमलं चारुचरिते गतास्ते मञ्चत्वं द्रुह्णहरिरुद्रेश्वरभृतः शिवस्वच्छच्छाया घटितकटप्रच्छदवटः त्वदीयानां भासां प्रतिफरणरागारुणतया शरीरी शृङ्गारो रसैव दिशां दोग्धिकुतुकम् अरालाकेशेषु प्रकृतिसरला मन्दहसिते शिरीशाभा चित्ते दृशतु उपलशोभा कुचतटे वृषं तन्वी मध्ये पृथुरजारोहविषये जगत्रातुं शम्भोः जयति करुणा काचिदरुणा कलङ्कः कस्तूरीरचनकरबिम्बं जलमयं कलाभिः कर्पूरैः मरकतकरण्डं निबिडितम् अतस्त्वद्भोगेन प्रीतनमिदं रिक्तकुहरं विधिर्भूयो भूयः निबिडेति नूनं तव कृते पुरारातेरन्तः परं ततस्त्वच्चरणयोः सपर्या मर्यादा तरलकरुणानाम् असुलभा तथा ह्येते नीताः शतमुखमुखाः सिद्धिमतुलां तव द्वारोपान्तस्थितिभिरणिमाद्याभिरमलाः कलत्रं वैधात्रं कति कति भजन्ते न कवयः श्रियो देव्याः को वा न भवति पतिः कैरपि धनैः महादेवं हित्वा तव सति सतीनामचरमे कुजाभ्यामासङ्गः क्वरवकतरोरप्यसुलभः गिरामाहुर्देवीं। द्रुहिणगृहिणीमागमविदः हरेः पत्नीं पद्मां हरसहचरीं मद्रतनयां तुरीया कापि त्वं दुरधिगमनिस्सीमहिमा महामाया विश्वं भ्रमेश परब्रह्ममहिषी कदा काले माता कथे कलितालक्तकरसं पिबेयं विद्यार्थी तव चरणनिर्णेजनजलं प्रकृत्या मूकानां च कविता कारणतया कदा धत्ते वाणी मुखकमलताम्बूलरसदां सरस्वत्या लक्ष्म्या विधिहरिसपत्नो विहरते रतेः पातिव्रत्यं शिथिलयति रम्येन वपुषा चिरञ्जीवन्नेव क्षपितपशुपाशव्यतिकरः परानन्दाभिक्षां रसयति रसं त्वद्भजनवान् प्रदीपज्वालाभिः दिवसकरनीराजनविधिः सुधासूतेश्चन्द्रोपजलवैः अर्घ्यरचना स्वकीयैः अम्भोभिः सलिलनिधिसौहित्यकरणं त्वदीयाभिर्वाग्भिः स्तवजननिवाचां सुतरीयं प्रदीपज्वालाभिः दिवसकरनीराजनविधिः सुधासूतेश्चन्द्रोपजलवैः अर्घ्यरचना स्वकीयैः अम्भोभिः सलिलनिधिसौहित्यकरणं त्वदीयाभिर्वाग्भिस्तवजननिवाचां सुतरीयम्। श्रीमत्परमहंसपरिविराजकाचार्यस्य श्रीमद्गोविन्दभगवत्पाद शिष्यस्य श्रीमच्छङ्करभगवत्पादकृतौ सौन्दर्यलहरी सम्पूर्णा।